इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। वित्तमन्त्री निर्मला सीतारमणवर्या संसदि 2025-26 आर्थिक सर्वेक्षणं प्रस्तुतवती। सर्वेक्षणे वर्तमान वित्तवर्षे देशस्य सकलगृहोत्पादस्य वास्तविक वृद्धिः 7.4% स्थातुम् अनुमिता अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य भारत यूरोपीय संघयोः मध्ये जातम् ऐतिहासिकं मुक्तव्यापारसन्धेः महत्त्वं प्रकाशयता महत्त्वाकांक्षी भारतस्य कृते, महत्त्वाकांक्षी युवानां कृते, आत्मनिर्भर भारतस्य कृते च मुक्तव्यापारः इत्यस्य वर्णनं कृतम्। सहैव निर्मातृभिः एषः अवसरः अधिगन्तुं प्रयासः विधातव्यः इति कथितम्। सर्वोच्च न्यायालयेन विश्वविद्यालय अनुदान आयोगस्य विनियमः 2026 इत्येषः स्थगितः। 77तमस्य गणतन्त्र समारोहस्य समापनं निदर्शयन् बीटिंग रिट्रीट समारोहः अद्य नवदिल्ल्याः विजयचौक इत्यत्र सम्पन्नः अभवत्। महाराष्ट्रस्य उपमुख्यमन्त्रिणः राष्ट्रवादी कांग्रेस दलस्य अध्यक्षः अजित पवारः इत्यस्य च अन्तिमसंस्कारः पुणे नगरस्य बारामती नगरे पूर्णराज्य सम्मानेन सह अभवत्। सर्वेषां दलानां नेतारः तस्य अन्तिमसंस्कारे भागम् अगृह्णन्। अपि च महिला प्रीमियर लीग इति क्रिकेट क्रीडायां यूपी वॉरियर्स इत्येतत् दलम् अद्य सायंकाले गुजरातस्य वडोदरा नगरे रॉयल चैलेंजर्स बेंगलुरु इत्यनेन दलेन सह क्रीडिष्यति। अथ वार्ताः विस्तरेण। आगामि वित्तीयवर्षे देशस्य जीडीपी इति सकलगृहोत्पादस्य वृद्धिमिति 7.4% यावत् भवितुं शक्नोति। 27-द्विसहस्रतमाब्दे देशस्य आर्थिकवृद्धिः 6.8%तः 7.2% यावत् भवितुम् अर्हति। वित्तमन्त्री निर्मला सीतारमणवर्यया अद्य संसदि उपस्थापितायाम् आर्थिकसमीक्षायाम् एतत् प्रख्यापितमस्ति। आर्थिक सर्वेक्षणानुसारं भारतीय अर्थव्यवस्था 26-द्विसहस्रतमे वित्तीयवर्षे प्रबल वृद्धिगतिं प्राप्नोति। प्रथम अग्रिमेषु अनुमानेषु जीडीपी इत्यस्य वास्तविक वृद्धिः 7.4% अस्ति, यस्य वृद्धिः बहुधा देशीय आग्रहात् प्रेरिता भवति। निजोपभोगः, अर्थनिर्माणं च विस्तारस्य समर्थनं निरन्तरं कुरुतः, परन्तु आपूर्तिपक्षे सेवाः प्रमुखयोगदानकर्तारः एव तिष्ठन्ति। अपरत्र देशे उत्पादन क्रियाकलापः सुदृढः अभवत्, कृषि च स्थिरतां प्रायच्छत्। सर्वेक्षणे इदमपि उल्लेखितं यत् वैश्विक आर्थिक पर्यावरणम् अनिश्चितम् अस्ति। भूराजनैतिक व्यवधानैः प्रमुखासु अर्थव्यवस्थासु व्यापार व्यवधानै च निर्मितमस्ति। आर्थिक समीक्षया इदमपि सूचितं यत् देशस्य सद्यः कृत आर्थिक प्रदर्शनं प्रादर्शयत् यत् अशान्ते वैश्विकार्थिक वातावरणे अपि स्थूल आर्थिक स्थिरतां वृद्धिं च धारयितुं शक्यते। आर्थिक सर्वेक्षणं देशस्य वर्तमान आर्थिक स्थित्याः भविष्य दृष्टिकोणस्य च समग्र समीक्षा अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य भारत यूरोपीय संघयोः मध्ये जाता ऐतिहासिकी मुक्त व्यापार सन्धिः प्रशंसिता अस्ति। अस्य सन्धेः महत्त्वं प्रकाशयन् श्रीमोदी महत्त्वाकांक्षी भारतस्य कृते, महत्त्वाकांक्षी यूनां कृते, आत्मनिर्भर भारतस्य कृते च मुक्त व्यापारः इत्यस्य वर्णनम् अकरोत्। अद्य आय व्ययकसत्रस्य द्वितीय दिवसे नवदिल्ल्यां संसद भवन परिसरे प्रधानमन्त्री प्रसारमाध्यमान् सम्बोधयन् आसीत्। ये फ्री ट्रेड फॉर एम्बिशियस भारत है, ये फ्री ट्रेड फॉर एस्पिरेशनल यूथ है, ये फ्री ट्रेड फॉर आत्मनिर्भर भारत है। और मुझे पक्का विश्वास है खास करके जो भारत के मैन्युफैक्चरर्स हैं वे इस अवसर को अपनी क्षमताएं बढ़ाने के लिए करेंगे। भारत यूरोपियन यूनियन के बीच मदर ऑफ ऑल डील्स जिसको कहते हैं वैसा समझौता हुआ है। ये एक अवसर है और इस अवसर का सबसे पहला मंत्र ये होता है कि हम क्वालिटी पर बल दें। हम अब जब बाजार खुल गया है तो उत्तम से उत्तम क्वालिटी लेकर के बाजार में जाएं। श्री मोदी सर्वान् संसद सदस्यान् राष्ट्रस्य विकासाय रचनात्मकरूपेण कार्यं कर्तुं प्रार्थयत्। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर इति चरदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
सर्वोच्च न्यायालयेन अद्य विश्वविद्यालय अनुदान आयोगाय आदेशः दत्तः यत् उच्च शिक्षण संस्थानानां समता संवर्धनं विनियमः 2026 इत्येषः स्थगितः भवेत्। न्यायालयेन विनियमानां विषये काश्चित् आपत्तयः प्रकटिताः, याः सामान्यवर्गस्य प्रति भेदभावयुक्ताः भवितुं शक्नुवन्ति। न्यायालयेन सूचितं यत् प्रख्यात न्यायविदानां समित्या विनियमानां पुनरवलोकनं कर्तव्यम्। न्यायालयः अवदत् यत् विनियमाः प्रथमदृष्ट्या अस्पष्टाः, दुरुपयोगाय समर्थाः च सन्ति। न्यायालयः 2026 विनियमस्य संवैधानिकतायाः विरोधं कुर्वतां तिसृणां रिट् याचनानां पक्षे विचारं कुर्वन् आसीत्। सर्वोच्च न्यायालयेन केन्द्राय विश्वविद्यालय अनुदान आयोगाय च याचिकानां विषये सूचना दत्ता, या मार्चमासस्य 19 दिनाङ्के प्रत्यर्पणीया आसीत्। तावत्पर्यन्तं नवनिर्मिताः नियमाः स्थगिताः सन्ति। न्यायालयेन इतोपि आदेशः दत्तः यत् 2022 विनियमाः तावन्मध्ये प्रवर्तयिष्यन्ते। महाराष्ट्रस्य उपमुख्यमन्त्रिणः राष्ट्रवादी कांग्रेस दलस्य अध्यक्षः अजित पवारः इत्यस्य च अन्तिमसंस्कारः पुणेनगरस्य बारामतीनगरे राजकीय सम्मानेन सह अभवत्। यः बारामती विमानस्थानकस्य समीपे विमानदुर्घटनायाम् एनसीपी प्रमुखः अन्ये च 4 जनाः मृताः अभवन्। तस्य पुत्रौ पार्थः जयः च विद्याप्रतिष्ठानक्षेत्रे अन्तिमसंस्कारं कृतवन्तौ। केन्द्रस्य राज्यस्य च अनेके वरिष्ठनेतारः अन्त्येष्टिक्रियायां भागम् अगृह्णन्। एतेषु केन्द्रीयमन्त्री अमितशाहः, नितिन गडकरी, महाराष्ट्रस्य मुख्यमन्त्री देवेन्द्र फडणवीसः, उपमुख्यमन्त्री एकनाथ शिंदे, भाजपादलाध्यक्षः नितिन नवीनः, एनसीपी दलप्रमुखः शरद पवारः, अन्ये बहवः नेतारः च आसन्। विमानदुर्घटना अन्वेषण विभागः दुर्घटनायाः कारणं ज्ञातुम् अन्वेषणं प्रारभत। नागरिक विमानयान मन्त्रालयः अद्य सूचितवान् यत् दुर्भाग्यपूर्णस्य विमानस्य कृष्णपेटिका पुनः प्राप्ता। मन्त्रालयः अवदत् यत् अन्वेषणं द्रुतगत्या प्रचलति तथा पूर्णतया पारदर्शकं कालबद्धं च अन्वेषणं सर्वकारस्य सर्वोच्च प्राथमिकता अस्ति। 77तमस्य गणतन्त्र समारोहस्य समापनं निदर्शयन् बीटिंग रिट्रीट समारोहः अद्य नवदिल्ल्याः विजय चौक इत्यत्र समाप्तः अभवत्। अस्मिन् अवसरे राष्ट्रपतिः द्रौपदी मुर्मू, उपराष्ट्रपति सीपी राधाकृष्णन्, प्रधानमन्त्री नरेन्द्र मोदी, रक्षामन्त्री राजनाथ सिंहः, अन्ये केन्द्रीयमन्त्रिणः च उपस्थिताः आसन्। अस्मिन् समारोहे भारतस्य जल स्थल वायु सेनानां बैण्डदलैः सह केन्द्रीय सशस्त्रबल सैन्यस्य दलमपि सशस्त्रसेनायाः अनुशासनम्, ऐक्यं, कालातीतम् आचरणं च प्रतिबिम्बयन्ती बैण्ड इत्यस्य प्रस्तुतिम् अकुर्वन्। अस्यां प्रस्तुतौ समृद्ध सैन्य परम्परायाः बलस्य च प्रदर्शनम् अपि सञ्जातम्। मुख्य आर्थिक परामर्शदः वी अनन्त नागेश्वरन् वर्यः अवदत् यत् आवधिक श्रम बल सर्वेक्षणस्य आरम्भात् आरभ्य देशे आजीविकायाः स्थितिः सुदृढा अभवत्। आर्थिक सर्वेक्षणं 20-25-26 इत्यस्मिन् विषये कथयन् श्रीनागेश्वरन् वर्यः अवदत् यत् 2023-24 तमे वर्षे निरुद्योगस्य मितिः 6% मिततः 3.2% यावत् न्यूना अभवत्। सः अवदत् यत् महिला श्रम बलस्य सहभागित्वं प्रायः 18% मितैः अङ्कैः वर्धितम् अस्ति। सीईए इत्यनेन अवदत् यत् वर्षस्य प्रथम 9 मासेषु निरुद्योगस्य मितिः अन्तिम त्रैमासिके निरन्तरं 5.4% मिततः 4.9% मितं यावत् न्यूना अभवत्। केन्द्रीय वाणिज्य उद्योग मंत्री पीयूष गोयल वर्यः अद्य पारस्पर विकासाय समृद्धये च भारत कनाडा देशयोः सहयोगं सुदृढं कर्तुम् उपायेषु विचाराणाम् आदानं प्रदानं च कृतवान्। नवदिल्ल्यां कनाडा देशस्य ऊर्जा प्राकृतिक संसाधन मन्त्री श्री टिम हॉजसन इत्यनेन सह उपवेशनावधौ उभयपक्षौ ऊर्जा सुरक्षायाः महत्वपूर्ण खनिज पदार्थानां नवीकरणीय ऊर्जाया च विषयेषु चर्चां कृतवन्तौ। महिला प्रीमियर लीग इति क्रिकेट क्रीडायां यूपी वॉरियर्स इत्येतद्दलम् अद्य सायंकाले गुजरातस्य वडोदा नगरे रॉयल चैलेंजर्स बेंगलुरु इत्यनेन दलेन सह क्रीडिष्यति। एषा क्रीडा भारतीय मानक समयानुसारं सायं 7:30 आरप्स्यते। इति वार्ताः।